स्वर्णलक्ष्मी माता की जय। जय जय स्वर्णलक्ष्मी माता की जय। जय जय शक्ति अम्मा की जय। जय जय नारायणी की जय। ओम सांग्रहण्येष्ट्याय यजते इवां जनतागुं संगृह्णानीति द्वादशारत्नीरसना भवति द्वादशमासात् संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधस्तमृद्यै सप्रतसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावदः कुरु सर्वमायुर्वासः अहिर्बुध्नय मन्त्रं मे गोपाय यवृषयस्त्रैविदा विदुः रजस्वामानि यजोगुंसि साहित्रेरमृता तदा यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्मज ब्रह्मा च आयुः कीर्तिं प्रजां ददुः स्वर्णमहालक्ष्म्यै नमः प्रसीद परमेश्वरी स्वर्ण महालक्ष्म्यै नमः अनंतकोटि प्रदक्षिण नमस्काराणि समर्पयामि अभूतिमसमृद्धिं च सर्वान् निर्नुद मे